श्री शंभो स्तुति नमामि शंभुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमाक्षयन्तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाभ्ययन्तं उमापतिं लोकगुरुं नमामि नमामि दारिद्रविदारणन्तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्धवबीजरूपं नमामि विश्वस्थितिकारणन्तं नमामि संहारकरं नमामि नमामि गौरी प्रियमाभ्ययन्तं नमामि नित्यं चरमाक्षरन्तं नमामि चिदरूपममेयभावं त्रिलोचनन्तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमे समुमे समादौ नमामि वेद त्रयलोचनन्तं नमामि मूर्तित्रयवर्जितन्तं नमामि पुण्यं सदसाद्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रतन्तं नमामि रूपापि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं संप्रतिहाव्यकाव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दान प्रियमीष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियन्तं शिरसा नमामि नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि नमाम्यजादीशपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानां इच्छार्थमक्षित्रितयं याच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः
अन्न प्रकारैः सकलोपचारैः संपूजितं सोममहं नमामि इति श्रीब्रह्मा महापुराणे शम्भुस्तुतिः सम्पूर्णा। श्री शम्भो स्तुति नमामि शम्भुं पुरुषं पुराणं नमामि सर्वाज्ञमपारभावं नमामि रुद्रं प्रभुमाक्षयन्तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययन्तं उमापतिं लोकगुरुं नमामि नमामि दारिद्रविदारणन्तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्धवबीजरूपं नमामि विश्वस्थितिकारणन्तं नमामि संहारकरं नमामि नमामि गौरी प्रियमाव्ययन्तं नमामि नित्यं चरमाक्षरन्तं नमामि चिदरूपममेयभावं त्रिलोचनन्तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमे समुमे समादौ नमामि वेद त्रयलोचनन्तं नमामि मूर्तित्रयवर्जितन्तं नमामि पुण्यं सदसाद्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रतन्तं नमामि रूपापि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं संप्रतिहाव्यकाव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दान प्रियमीष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियन्तं शिरसा नमामि नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि नमाम्यजादीशपुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानां
इच्छार्थमाक्षीत्रितयन्याइच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि इति श्रीब्रह्म महापुराणे शम्भुस्तुतिः सम्पूर्णा। श्रीशम्भुस्तुति नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमाक्षयन्तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाभ्ययन्तं उमापतिं लोकगुरुं नमामि नमामि दारिद्रविदारणन्तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्धवबीजरूपं नमामि विश्वस्थितिकारणन्तं नमामि संहारकरं नमामि नमामि गौरी प्रियमाभ्ययन्तं नमामि नित्यं चरमाक्षरन्तं नमामि चिदरूपममेयभावं त्रिलोचनन्तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमे समुमे समादौ नमामि वेद त्रयलोचनन्तं नमामि मूर्तित्रयवर्जितन्तं नमामि पुण्यं सदसाद्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रतन्तं नमामि रूपापि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं संप्रतिहाव्यकाव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियन्तं शिरसा नमामि नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यं उमाधवं देववरं नमामि
नमाम्यजादि सपुरंदरादि सुरासुरैरर्चित पाद पद्मं नमामि देवी मुखवादनानां इच्छार्थमक्षीत्रितयं याइच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि इति श्रीब्रह्मा महापुराणे शम्भुस्तुतिः सम्पूर्णा। श्री शम्भो स्तुति नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमाक्षयन्तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाभ्ययन्तं उमापतिं लोकगुरुं नमामि नमामि दारिद्रविदारणन्तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्धवबीजरूपं नमामि विश्वस्थितिकारणन्तं नमामि संहारकरं नमामि नमामि गौरी प्रियमाभ्ययन्तं नमामि नित्यं चरमाक्षरन्तं नमामि चिदरूपममेयभावं त्रिलोचनन्तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमे समुमे समादौ नमामि वेद त्रयलोचनन्तं नमामि मूर्तित्रयवर्जितन्तं नमामि पुण्यं सदसाद्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रतन्तं नमामि रूपापि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं संप्रतिहाव्यकाव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दान प्रियमीष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियन्तं शिरसा नमामि नमामि देवं भवदुःखशोक
विनाशनं चंद्रधरं नमामि नमामि गंगाधरमीश मीड्यं उमाधवं देववरं नमामि नमाम्यजादीश पुरंदरादी सुरासुरैरर्चित पाद पद्मं नमामि देवी मुखवादनानां इच्छार्थमक्षीत्रितयं याइच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्न प्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि इति श्रीब्रह्म महापुराणे शम्भुस्तुतिः सम्पूर्णा। श्रीशम्भुस्तुति नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमाक्षयन्तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाभ्ययन्तं उमापतिं लोकगुरुं नमामि नमामि दारिद्रविदारणन्तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्धवबीजरूपं नमामि विश्वस्थितिकारणन्तं नमामि संहारकरं नमामि नमामि गौरी प्रियमाभ्ययन्तं नमामि नित्यं चरमाक्षरन्तं नमामि चिदरूपममेयभावं त्रिलोचनन्तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमे समुमे समादौ नमामि वेद त्रयलोचनन्तं नमामि मूर्तित्रयवर्जितन्तं नमामि पुण्यं सदसाद्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रतन्तं नमामि रूपापि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं संप्रतिहाव्यकाव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दान प्रियमीष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि
नमामि विघ्नेश्वर नन्दिनाथं पुत्र प्रियन्तं शिरसा नमामि नमामि देवं भवदुःख शोक विनाशनं चन्द्रधरं नमामि नमामि गंगाधरमीश वीर्यं उमाधवं देववरं नमामि नमाम्यजादीश पुरंदरादि सुरासुरैरर्चित पाद पद्मं नमामि देवी मुखवादनानां इच्छार्थमक्षीत्रितयं याच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्न प्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि इति श्रीब्रह्म महापुराणे शम्भुस्तुतिः सम्पूर्णा। श्रीशम्भुस्तुति नमामि शम्भुं पुरुषं पुराणं नमामि सर्वाज्ञमपारभावं नमामि रुद्रं प्रभुमाक्षयन्तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययन्तं उमापतिं लोकगुरुं नमामि नमामि दारिद्रविदारणन्तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्धवबीजरूपं नमामि विश्वस्थितिकारणन्तं नमामि संहारकरं नमामि नमामि गौरी प्रियमाव्ययन्तं नमामि नित्यं चरमाक्षरन्तं नमामि चिदरूपममेयभावं त्रिलोचनन्तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमे समुमे समादौ नमामि वेद त्रयलोचनन्तं नमामि मूर्तित्रयवर्जितन्तं नमामि पुण्यं सदसाद्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रतन्तं नमामि रूपापि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं संप्रतिहाव्यकाव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्वं
नमामि दान प्रियमीष्ट देवं नमामि सोमेश्वरं स्वतंत्रं उमापतिं तं विजयं नमामि नमामि विघ्नेश्वर नंदिनाथं पुत्र प्रियंतं शिरसा नमामि नमामि देवं भवदुःख शोक विनाशनं चंद्रधरं नमामि नमामि गंगाधरमीश मीड्यं उमाधवं देववरं नमामि नमाम्यजादीश पुरंदरादि सुरासुरैरर्चित पाद पद्मं नमामि देवी मुखवादनानां इच्छार्थमक्षीत्रितयं याइच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्न प्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि इति श्रीब्रह्म महापुराणे शंभुस्तुतिः सम्पूर्णा। श्री शंभु स्तुति। नमामि शंभुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमाक्षयन्तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययन्तं उमापतिं लोकगुरुं नमामि नमामि दारिद्रविदारणन्तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्धवबीजरूपं नमामि विश्वस्थितिकारणन्तं नमामि संहारकरं नमामि नमामि गौरी प्रियमाव्ययन्तं नमामि नित्यं चरमाक्षरन्तं नमामि चिदरूपममेयभावं त्रिलोचनन्तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयंकरं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमे समुमे समादौ नमामि वेद त्रयलोचनन्तं नमामि मूर्तित्रयवर्जितन्तं नमामि पुण्यं सदसाद्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रतन्तं नमामि रूपापि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि
यज्ञेश्वरं संप्रतिहाव्यकाव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्वं नमामि दान प्रियमीष्टदेवं नमामि सोमेश्वरं स्वतंत्रं उमापतिं तं विजयं नमामि नमामि विघ्नेश्वर नन्दिनाथं पुत्र प्रियंतं शिरसा नमामि नमामि देवं भवदुःख शोक विनाशनं चंद्रधरं नमामि नमामि गंगाधरमीश मीढ्यं उमाधवं देववरं नमामि नमाम्यजादीश पुरंदरादि सुरासुरैरर्चित पादपद्मं नमामि देवी मुखवादनानां इच्छार्थमाक्षीत्रितयं याच्छत् पञ्चामृतैर्गन्धसुधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि इति श्रीब्रह्मा महापुराणे शम्भुस्तुतिः सम्पूर्णा। पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।